तदुपादतम् तद्विप्रासो विपण्यवो जागृवां सस्समिन्धते विष्णोर्यः परमं पदम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्री श्रीनिवास श्री वेंकटेश गोविंद गोविंद लक्ष्मी रमण गोविंद गोविंद धात्री रमण गोविंद गोविंद। ओम नमः सदसे नमः सदसस्पतये नमः सखेनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सभां मे रूपाय सभ्याः सभासदः यावतः कुरु सर्वमायरुपासदाभ्यः श्रीमहाभागवर्जनेभ्यो श्रीवैष्णवेभ्यो नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। रत्नं सुजनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते श्रीं स्मरामि। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोद्भोजध्रुवाणि धर्मधर्मम कल्याणभायनं यत्र जायते पुरुषस्तमजन्नित्यं व्रजामि शरणं हरिम्। सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः। लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषामिन्देवरस्यामो हृदयस्थो जनार्दनः। रामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यस्य त्वरदवत्राज्याः पारिषज्याः परस्सदम् विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। स्मार्तादिकं कर्म निखिलं येन सूत्रितम् तस्मै समस्तवेदार्थविदे विघ्नसे नमः। लक्ष्मीनारायणाभ्यां नमः। श्रीमते विघ्नसे नमः। चत्रिजस्यपेभ्यो नमः। भगवतो फलेन भगवतो वीर्येण भगवतस्तेजसा कर्मणा भगवतानुगृहीतो भगवन् ध्यात्वा भगवन् कर्म करिष्यामि तद्भगवानुमन्यता। रामन्तु भूतानि पिशाचाः प्रेतदुश्चकाः येषात्र देवता भविष्यन्ति। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। उमापोज्योतिरसामृतं ब्रह्म भूर्भुवः सुवरम्। भगवताज्ञया भगवत्प्रीत्यर्थं शुभे शोभने अभ्युदय मुहूर्ते श्रीमहाविष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे आदिवराहक्षेत्रे श्रीवेङ्कटेश्वरस्वामिनः दिव्यचरणारविन्दसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन प्रभवादि षष्ठिसंवत्सराणां मध्ये श्री शोभकृन्नाम संवत्सरे उत्तरायणे हेमन्त ऋतौ शुभयोग शुभकर्ण शुभमुहूर्त एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य श्रीमृगलाण्डकोटिब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य अखिलेय प्रत्यनीककल्याणगुणाकरस्य अवाप्त समस्तकामस्य निखिल जयदुद्भवस्थितिसंहारकारणस्य सकल मुनिजन हृदयारविन्द निवासस्य श्री वैखानस प्रशंसमान पञ्चपदयोहात्मकस्य साधुजन प्रार्थना साधकीकरणचरण वैभवोद्भायितस्य अस्य देवदेवस्य एतत् क्षेत्राधिनायकस्य श्री भूनीला समेत श्रीवेङ्कटेश्वरस्वामिनः परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम् आयतानां सर्वेषां भक्तजनानां च सर्वाभीष्टफलसिद्ध्यर्थं स्वां क्रियमाण श्रीनिवास दिव्यानुग्रह विशेष होमाख्यकर्मणि शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थम् अभ्युदयार्थं च स्वस्ति पुण्याहं करिष्यन्। आदौ निर्विघ्नेन प्रथमात्यर्थं विश्वत्सेनाराधनं तदञ्च कलशाराधनं करिष्ये। धारा सत्यशुमानसे सरत्सरिच्छ परिपूरितेषु। अपोब्रह्मन् प्रतिपारयिष्ये शृणोमि धत्तागुं सुचरितं शर्मा। शिवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा पोता पोतमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः भूता ब्रह्म। अपवित्रेण भूता सूर्यस्य रश्मिभिः। आपो सर्वं विश्वाभूतान्यापः प्राणा वा आपः पशव आपोन्नमापमृतमापः सम्राडापो विराडापः स्वराडापश्चन्दागुस्यापो ज्योतिगुस्यापो यजोगुस्यापः सत्यमापः सर्वा देवता आपो भूर्भुवः स्वरापो। सर्वतीर्थजलं पुण्यं पावनं सर्वकारणं विश्वपादात्मं सत्यं सर्वमङ्गलदायिना। ब्रह्मणा संवृतं मिथ्यमन्त्रभूतं स्वभावहं। कावेरी रङ्गभद्राज विष्णवेनि च गौतमी। विश्वक्सेनाय नमः। प्रत्यक्षदेवं दर्शयामि। विश्वक्सेनाय नमः। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। विश्वक्सेनाय नमः। फलोपहारं निवेदयामि। विश्वक्सेनाय नमः। पानीयं समर्पयामि। ताम्बूलं समर्पयामि। नीराजनं दर्शयामि। ॐ सेनानादाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात्। विश्वक्सेनाय नमः। सर्वोपचारान् समर्पयामि। विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः। तस्मान्ज्ञानमुपासीता कर्मणान् विघ्नशान्तते। आरम्भे कर्मणां पुष्टे विज्ञानां प्रथमाप्यते। कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनो। भवत्यनुज्ञातः पुण्यं पुण्याहं वाचयिष्ये। वाच्यताम्। पुण्याहं करोमि। कुरुष्व। सुप्रोक्षितम्। अस्तु। प्रजापतिः प्रियतां। प्रियतां प्रजापतिः। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः। शुभानि वर्धन्तां वर्धन्तां शुभानि। अस्य देवदेवस्य भगवतो नारायणस्य श्रियपतेः पुरुषोत्तमस्य आदिमध्यान्तरहितस्य एतत्क्षेत्राय नायकस्य श्रीभूनीला समेत श्रीवेङ्कटेश्वरस्वामिनः प्रीत्यर्थं लोकक्षेमार्थम् आयतानां सर्वेषां भक्तजनानां च सर्वाभीष्टफलप्राप्त्यर्थरूपं क्रियमाण श्रीनिवास दिव्यानुग्रह विशेष होमाच कर्माणि अस्मिन् कर्मण्यभियोक्त सर्वोपचरणद्रव्यसिद्ध्यर्थरूपं क्रियमाण पुण्याः कर्मणि पुण्याहं भवन्तो ब्रुवन्तु। पुण्याहं कर्मणस्तु। सर्वत्र प्रोक्षणार्थरूपं क्रियमाण पुण्याः कर्मणि पुण्याहं भवन्तो ब्रुवन्तु। पुण्याहं कर्मणस्तु। सर्वत्र प्रोक्षणार्थरूपं क्रियमाण पुण्याः कर्मणि पुण्याहं भवन्तो ब्रुवन्तु। पुण्याहं कर्मणस्तु। इन्द्रो वृद्धस्रवा स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्योऽरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु। सेव्यमान मुनिजन हृदयारविन्द निवासस्य श्री वैखानस प्रशंसमान पंचवती योहात्मकस्य साधुजन प्रार्थना साधकीकरण चरण वैभवोद्भायितस्य अस्य देवदेवस्य यत्क्षेत्राधिनायकस्य श्री भूनीला समेत श्रीवेङ्कटेश्वर स्वामिनः प्रीत्यर्थं लोकक्षेमार्थं सर्वेषां भक्तजनानां च सर्वाभीष्टफलप्राप्त्यर्थरूपं क्रियमाण श्रीनिवास दिव्यानुग्रह विशेषहोमाख्य कर्मणि अस्मिन् कर्मण्युपयुक्त सर्वोपचरण द्रव्य शुद्ध्यर्थरूपं क्रियमाण पुण्याः भगवद्यजन कर्मणि पुण्याहं स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ति। सर्वत्र प्रोक्षणार्थरूपं क्रियमाण पुण्याः भगवद्यजन कर्मणि पुण्याहं स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ति। स्वस्ति भवन्तो ब्रुवन्तु। कर्मणे स्वस्ति। हव्ये नमसोपसत्या मित्रं देवं मित्रधेयन्नोऽस्तु। अनुराधान् हविषा वर्धयन्तः। जीवेम सरदस्य वीराः। त्रीणि वै देवानां वृद्धानि। त्रीणि चन्दागंसि त्रीणि सवनानि। मे लोकाः। वृद्धामेव तद्वीर्येषु लोकेषु प्रतितिष्ठति। अस्य देवदेवस्य यत्क्षेत्राधिनायकस्य श्रीभूनीला समेत श्रीवेङ्कटेश्वर स्वामिनः प्रीत्यर्थं लोकक्षेमार्थम् आयतानां सर्वेषां भक्तजनानां च सर्वाभीष्टफलप्राप्त्यर्थरूपं क्रियमाण श्रीनिवास दिव्यानुग्रह विशेषहोमाख्य कर्मणि अस्मिन् कर्मण्युपयुक्त सर्वोपचरण द्रव्य शुद्ध्यर्थरूपं क्रियमाण पुण्याः भगवद्यजन कर्मणि पुण्याहं वृद्धिं भवन्तो ब्रुवन्तु। सहस्रधारेण भावान्यः पुनन्तु मा। प्राजापत्यं पवित्रं। आध्यामगम हिरण्मयो। तेन ब्रह्मविदो वयं तं ब्रह्म पुनीमहे। पुनेते धामा पुना। सोमस्वस्त्या वरुणः समेत्या। राजा ब्रह्मणाभिः पुनातु मा। जातवेदा मूर्धयं च पुनातु। आवृणीमहे। गातुं यज्ञाय। यज्ञपतये। देवी स्वस्तिरस्तु नः। मानुषेभ्यः। ऊर्ध्वं जिगातु भेषजम्। अस्तु द्विपदे। संचतुष्पदे। शान्ति शान्ति शान्तिः। देवाऋत्युजामार्जयन्तां दक्षिणायां दिशि मासाः पितरो मार्जयन्तां प्रेत्यां दिशि गृहाः पशवो मार्जयन्तां उदीच्यां दस्यापवौषधयो वनस्पतयो मार्जयन्तां ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञमतरमार्जयन्तामुदराजरेर्नागेभ्यो मार्जयन्ताम्। अनोरणीयान् महतो महीयान् आत्मा गुहायां निहितोश्च जन्तोः। प्रसादात्महिमानमेष आस्पते प्रजानि अस्मान् स्वावेशो अनमीव भवानः। यत्ते महे प्रजन्नादिदश्वशन्ने तद्विपदे सञ्चतुष्पदे। आस्पते सत्मया सुतं सदा ते दक्षेमहिरण्मया जातुमच्च। आवह क्षेममतयोगे वरण्या यूयं पात स्वस्ति विश्वदानः। वास्तोऽस्पते विश्वारूपाण्याविशन्। सखासु सेव एदिनः। वरुणाय नमः विश्वक्सेनाय नमः पुनः पात्यार्घ्याचमनानि समर्पयामि। वरुणाय नमः विश्वक्सेनाय नमः यदा स्मृतास्थानं प्रवेशयामि। शोभनार्थं क्षेमाय पुनरागमनाय च। ओम भूः क्रियमाण श्रीनिवास दिव्यानुग्रह विशेष होमाच कर्मणि सज्जोऽन्तरार्पणं करिष्ये। सत्यमृथापायं छुरिजन्मानुस्त्रियपावकापमाश्च विष्ठाश्रश्चयो नमस्तश्चिवः। ब्रह्माणमावाहयामि। नमः इदमासनम्। ओमिन्द्रं प्रयन्तं वपरेन्द्रग्रश्रवन्तकं सवितारमिन्द्रं ददाति। कृतश्च लोकमिन्द्रं मन्ये पितरं मातरं च। ओमिन्द्रमावाहयामि। इन्द्राय नमः इदमासनम्। ओं यमादाधार पृथिवीं यमाध्यामति सूर्यः। मृत्युस्थेन प्राणानां वायूनां ओं यममावाहयामि। यमाय नमः इदमासनम्। एतेषु वर्णये सहस्रं यज्ञया पाशाभिजिता पुरुत्रा। तेभ्यो न इन्द्रस्य विरोधविश्वविश्वे देवां ओं वर्णमावाहयामि। वरुणाय नमः इदमासनम्। सोमादेनकं सोम अर्वन्तमासकं सोमो वीरङ्करमन्यं दधाति। धन्यं विरक्तुं तथेयं विरस्त्रवणं योरदारुदस्मै। ओं कुबेरमावाहयामि। सोमाय नमः इदमासनम्। ओं सोमादेनकं सोम अर्वन्तमासकं सोमो वीरङ्करमन्यं दधाति। धन्यं विरक्तुं सभेयं विरस्त्रवणं योरदारुदस्मै। ओं सोममावाहयामि। सोमाय नमः इदमासनम्। आवाहितङ्करार्पणदेवताभ्यो नमः। पाद्यं समर्पयामि। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। पुष्पैः पूजयामि। ब्रह्मणे नमः इन्द्राय नमः यमाय नमः वरुणाय नमः सोमाय नमः नानाविधपरमपत्रपुष्पाक्षरपूजान् समर्पयामि। सर्वाभ्यो देवताभ्यो नमः। दिव्यश्रीचन्दनं समर्पयामि। धूपमाग्रापयामि। दीपं दर्शयामि। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। फलोपहारं निवेदयामि। ॐ नमो नारायणाय सर्वोपचारपूजां समर्पयामि। ॐ या जाता वोषधयो देवेभ्यस्त्रीडं पुरा बन्धामि बभ्रूणामहगं शतं दामानि सप्त च बधामानि सहस्रमुत वोरुहः। तथा शतक्रत्वा योऽयमिमं मे अगदं कृता। पुष्पावती प्रसोवती फलिनीरफलावता। अश्वायव सजित्वरीर्वीरदः पार इष्णवः। कीर्तिमातरस्तत्त्वो देवीरुपब्रुवे। कपालं सविघ्नतीरितरपश्चातयमानाः। ॐ दिशां पतिं नमस्यामि सर्वकामफलप्रदां। कुर्वन्तु सबलं कर्म कुर्वन्तु सततं शुभम्। यतोऽसरयः सङ्गच्छन्ते सोमेन सह राज्ञा। यत्ते करोति ब्राह्मणस्तगो राजन् पारयामसि। यतोऽसरयः सङ्गच्छन्ते सोमेन सह राज्ञा। यत्ते करोति ब्राह्मणस्तगं राजन् पारयामसि। दिशां पतिं नमस्यामि सर्वकामफलप्रदां। कुर्वन्तु सबलं कर्म कुर्वन्तु सततं शुभम्। ओं भूः क्रियमाण श्रीनिवास दिव्यानुग्रह विशेष होमकर्मणि रक्षासूत्रधारणार्थं रक्षासूत्रपूजां च करिष्ये। ओं सजेव हव्यामृतसजेनागं सजगं हिराम्यत्वरगं सजिभ्यः। दत्तान् तपसो जहर्तान् स्वयं पुरग्रे मृतगे मृताय। रक्षासूत्रेषु ओं शेषमावाहयामि। सहस्रशीर्षमावाहयामि। अनन्तमावाहयामि। नागराजमावाहयामि। शेषाय नमः इदमासनम्। शेषाय नमः पाद्यं समर्पयामि। शेषाय नमः अर्घ्यं समर्पयामि। शेषाय नमः आचमनीयं समर्पयामि। शेषाय नमः पुष्पैः पूजयामि। ओम शेषाय नमः, सहस्रशीर्षाय नमः, अनंताय नमः, ओम नागराजाय नमः, नानाविध परिमलपत्र पुष्पाक्षर पूजान् समर्पयामि। शेषाय नमः। दिव्यश्री चंदनं समर्पयामि। शेषाय नमः। परिमल धूपमाग्रापयामि। शेषाय नमः। दीपं दर्शयामि। अर्घ्यं समर्पयामि। आचमनीयं समर्पयामि। शेषाय नमः। फलोपहारं निवेदयामि। सर्वोपचार पूजां समर्पयामि। ओम स्वस्ति नो आमिमीतामश्विना भज स्वस्ति देव्यतिथिरनर्वणः। स्वस्ति पूषा असुराददातुनः स्वस्ति द्यावा पृथिवी सचेतना। वायुमुपब्रवामहे सोमं स्वस्ति भवानश्चयस्पतिः। बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः। देवानो अद्य स्वस्तये वैश्वानरवसुरज्ञ स्वस्तये देवावन्तु भव स्वस्तये। स्वस्तिरत्रः पार्तं वसः। स्वस्ति मित्रा वरुणा स्वस्ति मध्ये रेवती। स्वस्ति न इन्द्रस्याज्ञस्य स्वस्ति न आदिते कृधे। स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा विवाह। पुरत्रता जानता सङ्गमेमहे। जयनं दार्क्षमरिष्टनेमिर्महद्भूतं वायसं देवतानाम्। असुरज्ञमिन्द्रसकं समक्ष बृहद्यसो नाम विवारुहेम। अम्भामुचमान्यरसञ्जयन् मनसा जटाक्षम्। वेदवाणि शरणं प्रपद्ये स्वस्ति भागे स्वभयना अस्ति। शुभगुं शुभं शुभगुं शुभं। शेषाय नमः। सर्वोपचार पूजान् समर्पयामि। स्वामिनः विशेष आराधनं करिष्ये। ఓం నమో వెంకటేశాయ. శ్రీనివాస దివ్యానుగ్రహ హోమానికి విచ్చేసినటువంటి భక్తులు, అలాగే ఎస్వీబీసీ మాధ్యమం ద్వారా వీక్షిస్తున్నటువంటి భక్తులందరూ కూడా శ్రీనివాస దివ్యానుగ్రహ విశేష హోమ సంకల్పాన్ని పలకాల్సిందిగా తెలియజేస్తున్నాం. అందరూ చెప్పండి, ఓం నమో వెంకటేశాయ. ఓం నమో వెంకటేశాయ. శ్రియఃకాంతాయ. శ్రియఃకాంతాయ. కళ్యాణ. కళ్యాణ. నిధయే. నిధయే. నిధయేర్థినాం. నిధయేర్థినాం. శ్రీవేంకట. శ్రీవేంకట. నివాసాయ. నివాసాయ. శ్రీనివాసాయ. శ్రీనివాసాయ. తే నమః. తే నమః. అస్యాం. అస్యాం. శుభతిదో. శుభతిదో. అస్య. అస్య. దేవదేవస్య. దేవదేవస్య. భగవతో. భగవతో. నారాయణస్య. నారాయణస్య. శ్రియః. శ్రియః. పతేః. పతేః. పురుషోత్తమస్య. పురుషోత్తమస్య. శ్రీమతే. శ్రీమతే. అఖిలాండకోటి. అఖిలాండకోటి. బ్రహ్మాండ. బ్రహ్మాండ. నాయకస్య. నాయకస్య. అస్మిన్. అస్మిన్. శేషాచల. శేషాచల. నివాసినః. నివాసినః. శ్రీభూనీల. శ్రీభూనీల. సమేత. సమేత. శ్రీ. శ్రీ. శ్రీనివాస. శ్రీనివాస. దివ్య. దివ్య. అనుగ్రహ. అనుగ్రహ. ప్రసాద. ప్రసాద. సిద్ధ్యర్థం. సిద్ధ్యర్థం. మమ. మమ. అందరూ కూడా మీ గోత్రనామాలు చెప్పుకోండి. గోత్రోద్భవస్య మీ ఇంట్లో పెద్దవాళ్ళ పేర్ల దగ్గర నుంచి చిన్నపిల్లల పేర్ల వరకు అందరూ మనసులో స్మరించుకోండి. గోత్రోద్భవస్య నామధేయస్య ధర్మపత్ని సమేతస్య సపుత్రకస్య సపుత్రికాయాః సహకుటుంబానాం. అందరూ చెప్పండి, మమ. మమ. సహ. సహ. కుటుంబానాం. కుటుంబానాం. క్షేమ. క్షేమ. స్థైర్య. స్థైర్య. ధైర్య. ధైర్య. వీర్య. వీర్య. విజయ. విజయ. అభయ. అభయ. ఆయుః. ఆయుః. ఆరోగ్య. ఆరోగ్య. ఐశ్వర్య. ఐశ్వర్య. అభివృద్ధి. అభివృద్ధి. సిద్ధ్యర్థం. సిద్ధ్యర్థం. ధర్మ. ధర్మ. అర్థ. అర్థ. కామ్య. కామ్య. మోక్ష. మోక్ష. చతుర్విధ. చతుర్విధ. పురుషార్థ. పురుషార్థ. ఫల. ఫల. సిద్ధ్యర్థం. సిద్ధ్యర్థం. మమ. మమ. ఇష్టకామ్యార్థ. ఇష్టకామ్యార్థ. మనోవాంఛ. మనోవాంఛ. ఫల. ఫల. సిద్ధ్యర్థం. సిద్ధ్యర్థం. మమ. మమ. మనస్సంకల్పిత. మనస్సంకల్పిత. సర్వకార్య. సర్వకార్య. ఆనుకూల్యత. ఆనుకూల్యత. సిద్ధ్యర్థం. సిద్ధ్యర్థం. మమ. మమ. వ్యాధిచోర. వ్యాధిచోర. దుర్భిక్ష. దుర్భిక్ష. అనావృష్టి. అనావృష్టి. రాజ్య. రాజ్య. బాధాది. బాధాది. సమస్త. సమస్త. ఉపద్రవ. ఉపద్రవ. శాంత్యర్థం. శాంత్యర్థం. మమ. మమ. మనోభీష్ట. మనోభీష్ట. ఫల. ఫల. సిద్ధ్యర్థం. సిద్ధ్యర్థం. మమ. మమ. వృత్తి. వృత్తి. వ్యవసాయ. వ్యవసాయ. వ్యాపార. వ్యాపార. ఉద్యోగ. ఉద్యోగ. సమస్త. సమస్త. రంగేషు. రంగేషు. శుభఫల. శుభఫల. అవాప్యర్థం. అవాప్యర్థం. మమ. మమ. సకల దోష. సకల దోష. పరిహారార్థం. పరిహారార్థం. శ్రీభూనీల. శ్రీభూనీల. సమేత. సమేత. శ్రీ. శ్రీ. శ్రీనివాస. శ్రీనివాస. దివ్య. परिपूर्ण अनुग्रह प्रसाद फल सिद्ध्यर्थं श्री श्रीनिवास दिव्य अनुग्रह विशेष होमं श्रीमत् वैखानस भगवत् शास्त्रोक्त मार्गेण आचार्य मुखेन कारयिष्ये सर्वं श्री श्रीनिवास दिव्य चरणारविंद अर्पितमस्तु। ओम नमो वेंकटेशाय। ఓం స్వామివారికి రక్షాబంధన ధారణ జరుగుతోంది. నమస్కారం చేసుకోండి. విష్ణుర్మాం రక్షత చక్రవర్తందన పూర్వగో సత్యర్దక్షిణమపరంగదో చేన్నందకో దస్తాద్వాసికిరంతరేష్వితరేస్త్రాః విద్వా విజ్ఞాదేశ ప్రసాదాదింద్ర భయాత్ దుఃఖాద్యమావరణ విక్రమాత్ కుబేరార్దక్షయార్తే సర్వాభ్య ఊనాభ్య సమ్యక్ సుమనస సర్వే రక్షంతు. ఏడుకొండలవాడ వెంకటరమణ గోవింద, లక్ష్మీరమణ గోవింద, శ్రియే జాత స్త్రియానిధియాయ శ్రియం వయో చరితృభ్యో దదాతి. త్ర్యంబసానామృతత్వమాయన్ భవంతి సత్యాస్తమిధామితత్రౌ. స్వస్తిరా విశస్పతిర్పుత్రః విమృధో వశే. ఇంద్రపురేతురస్వస్తిదా భయంకరః. మేదినీ దేవీ వసుంధరా స్యాత్ వసుధా దేవీ వాసవే. బ్రహ్మవర్చస పితృణాం శ్రోత్రం విష్ణుర్మనః. ధాత్రీ రమణ గోవింద. ఓం స్వస్తిదా విశస్పతిర్పుత్రః విమృధో వశే. ఇంద్రపురేతురస్వస్తిదా భయంకరః. ఓం తద్విష్ణు పరమం పదం సదా పశ్యంతి సూరయः దివేవ చక్షురా తదం తద్విప్రాస విపన్యవో జాగ్రవాం సస్సమింధతే విష్ణోర్యత్పరమం పదం శ్రియః కాంతాయ కళ్యాణ నిధగే నిధగేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ మంగళం. ఆర్తత్రాణ పరాయణుడు అంటే మనకుండేటువంటి బాధలని సమస్యలని తను స్వీకరించి మనల్ని అనుగ్రహించేటువంటి పరమాత్మ. అందుకే ఆయన ఆర్తత్రాణ పరాయణుడు అయ్యాడు. ఆయన దగ్గరికి రావటం అంటే, ఆయన దగ్గర ఉండటము అంటే సాక్షాత్తు శ్రీమన్నారాయణుని సన్నిధిలో ఉండటం. ఇక్కడ కూర్చోవటం, ఈ గాలి పీల్చటం, ఇక్కడుండేటువంటి ఈ మొత్తాన్ని, ఈ సుమధురమైనటువంటి ఈ అద్రి సౌందర్యాన్ని మనం వీక్షించటం, ఇవన్నీ కూడా పురాకృతమైనటువంటి జన్మ విశేషాలు. అందుకే అన్ని వేదాలు చదివిన ఫలితం ఏమిటి అంటే శ్రీ వెంకటాచల పర్వత వీక్షణము అని చెప్పాడు. మరి ఎంత భాగ్యముంటే ఈనాడు మనం శ్రీనివాస దివ్యానుగ్రహ విశేష హోమంలో ఇక్కడ కూర్చొని కట్టెదురా వైకుంఠము తానా చైన కొండ అని చెప్పి ఆ వైకుంఠ పర్వతమును మనం వీక్షిస్తూ ఆ పర్వత శ్రేణుల కింద మనం కూర్చొని స్వామివారి దివ్యానుగ్రహ విశేష హోమాన్ని మన కోసం భక్తులందరూ ఆయన దగ్గరికి వచ్చి ఆయన దర్శనం చేసుకొని ఆ దర్శన ఫలప్రాప్తిని పొందటానికి ఎంత తపిస్తారో పరమాత్మ భక్తజనుల్ని రక్షించడానికి అంతే తపిస్తూ ఉంటాడు అట. భక్తితో, ప్రపత్తితో, ఆర్తితో పరమాత్మను మనం సేవిద్దాం. పరమాత్మ అనుగ్రహానికి సంపూర్ణంగా ఆయన కృపాకటాక్ష వీక్షణాలకు మనం పాత్రలం అవుదాము. జరిగేటువంటి దివ్యానుగ్రహ విశేష హోమాన్ని వీక్షిద్దాము. ఆ దివ్యానుగ్రహ విశేష హోమ ఫలితాన్ని మనందరం కూడా పొందుదాము. చక్కగా అష్టోత్తరనామాలతో పూజ జరుగుతూ ఉంటుంది. అందరూ కూడా మీ మనస్సులో ఓం నమో వెంకటేశాయ అని అనుకుంటూ ఉండండి. ఓం కేశవాయ నమః నారాయణాయేత్య పరిష్టాత్ ఓమిత్యేకాక్షరం నమైతి ద్వే అక్షరే నారాయణాయేతి పంచాక్షరాణి ఏతద్వై నారాయణస్యాష్టాక్షరం పదం యో హవే నారాయణస్యాష్టాక్షరం పదమధ్యేతి అనవబ్రవః సర్వమాయరేతి ఇంద్రే ప్రాజాపత్యో రాజస్పోషం గోపత్యో తథామృతత్వమశ్నుతే తథామృతత్వమశ్నుతయీతి ఏవం వేద ఇత్యుపనిషత్ విష్ణుः సర్వేషామధిపతిः పరమః పురాణः పరలోకానామజితాజితాత్మం భవతే భవాయ నమః అభిషేకాది సంస్కారాన్ వ్యాఖ్యాస్యామః సంగమన గర్భాదాన పుంసవన శ్రీమంత విష్ణుబలి జాత కర్మోత్థాన నామకరణాన్న ప్రాసన ప్రవాసాగమన పిండవత్తన చౌలోపనేన పారాయణ వ్రతబంధ విసర్గ ఉపాక్రమ సమావర్తన పాణిగ్రహణానేతి అష్టా సంస్కారాः శారీరాः అథాజ్ఞో నిత్య హోమాంతే నిత్యాచ్చ సర్వదేవాశ్చ భవతి అగ్నిర్వై దేవానా అవమః విష్ణుః పరమః తదంతరేణ సర్వా అన్యా దేవతాః ఇతి బ్రాహ్మణో తస్మాత్ గృహే పరమం విష్ణుం ప్రతిష్టాప్య సాయం ప్రాతర హోమాంతే అర్చయతి యజ్ఞేశ్వరేణ తత్సంపూర్ణం భవతి ఇది శృతిః స్వాతంత్రతో నిత్యం గృహే దేవాగతనేవ భక్త్యా భగవంతం నారాయణమర్చతే తద్విష్ణోః పరమం పదం గచ్చతీతి విజ్ఞాయతే ఇచ్చామో మహాభాగం రఘువీరం మహాబలం తదేన మహతాయాంతన్ రామం చిత్రావృతారణం తందృష్ట్వా శత్రుహంతారం మహర్షీణాం సుఖావహం బహువష్టా వైదేహి భక్తారం విరజస్వమే తాసామావిర్వోచ్చరి స్వయమానముకాంబుధః పీతాంబరధర స్వగ్రే సాక్షాన్మన్మదమన్మదః వైకుంఠేతి పరే లోకే శ్రియా సార్థం జగత్పతిః విశ్చరచింత్యాత్మా భక్తేర్భాగవతైः సహ పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం సంస్థాపనార్థాయ సంభవామి యుగే యుగే తథా పురశంకరథాంగకల్పకధ్వజారవింద్రాంకుశవజ్రలాంఛనో విక్రమత్వచ్చరణాంబుదత్వయం మదీయమూర్ధ్యానమలంకరిష్యతి అఖిల భువన జన్మస్తేమ భంగాదనీలే వినత పిబత భూత వ్రాతరక్షైక దీక్షే సరస్వదీప్తే బ్రహ్మణి శ్రీనివాసే భవతమో పరస్మిన్ క్షేమసే భక్తిరూపా వెంకటాద్రి సమం స్థానం బ్రహ్మాండే నాస్తి కించన వెంకటేశ సమో దేవో న భూతో న భవిష్యతి ఓం కేశవాయ నమః ఓం నారాయణాయ నమః ఓం మాధవాయ నమః ఓం గోవిందాయ నమః ఓం విష్ణవే నమః ఓం మధుసూదనాయ నమః ఓం త్రివిక్రమాయ నమః ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం ఋషికేశాయ నమః ఓం పద్మనాభాయ నమః ఓం దామోదరాయ నమః ఓం శంకర్షణాయ నమః ఓం వాసుదేవాయ నమః ఓం ప్రద్యుమ్నాయ నమః ఓం అనిరుద్ధాయ నమః ఓం పురుషోత్తమాయ నమః ఓం అధోక్షదాయ నమః ఓం నారసింహాయ నమః ఓం అచ్యుతాయ నమః ఓం జనార్దనాయ నమః ఓం ఉపేంద్రాయ నమః ఓం హరయే నమః ఓం శ్రీకృష్ణాయ నమః ఓం వెంకటేశాయ నమః ఓం శ్రీ వెంకటేశాయ నమః ఓం శేషాద్రిలయాయ శ్రీ వెంకటేశాయ నమః ఓం వృషధర్గోతరాజ శ్రీ వెంకటేశాయ నమః ఓం విష్ణవే శ్రీ వెంకటేశాయ నమః ఓం సతంజనగిరీశాయ శ్రీ వెంకటేశాయ నమః ఓం వృషాద్రిపతయే శ్రీ వెంకటేశాయ నమః ఓం మేరపుత్రగిరీశాయ శ్రీ వెంకటేశాయ నమః ఓం సరస్వామి మితిడేజుషే శ్రీ వెంకటేశాయ నమః ఓం కుమారాకల్పసేవ్యాయ శ్రీ వెంకటేశాయ నమః ఓం వజ్రదగ్విషాయ శ్రీ వెంకటేశాయ నమః ఓం సువర్చలా సుతన్యస్త సైనాపత్యవరదాయ శ్రీ వెంకటేశాయ నమః ఓం రామాయ। श्री वेंकटेशाय नमः ओम पद्मनाभाय श्री वेंकटेशाय नमः ओम सदावाय स्तुताय श्री वेंकटेशाय नमः ओम त्यत्यवैकुण्ठलोकाय श्री वेंकटेशाय नमः ओम गिरिकुंज विहारिणे श्री वेंकटेशाय नमः ओम हरिचंदन गोत्रेन्द्र स्वामिने श्री वेंकटेशाय नमः ओम शंकराजन नेत्राब्ज विषयाय श्री वेंकटेशाय नमः ओम वसुपरिचत्रात्रे श्री वेंकटेशाय नमः ओम कृष्णाय श्री वेंकटेशाय नमः ओम आब्धिकन्या परिर्वक्त वक्षसे श्री वेंकटेशाय नमः ओम वेंकटेशाय श्री वेंकटेशाय नमः ओम सनकादि महायोगी पूजिताय श्री वेंकटेशाय नमः ओम देवचि प्रमुखानंद दैत्य संघ प्रणाशने श्री वेंकटेशाय नमः ओम श्वेतद्वीप वसुन्मुक्ता पूजितांग्रयुगाय श्री वेंकटेशाय नमः ओम शेष पर्वत रूपत्व प्रकाशन पराय श्री वेंकटेशाय नमः ओम स्थानस्थामि पितार्क्षाय श्री वेंकटेशाय नमः ओम तार्क्षाचल निवासिने श्री वेंकटेशाय नमः ओम माया गूढ़ विमानाय श्री वेंकटेशाय नमः ओम गरुड़ स्कंदवासिने श्री वेंकटेशाय नमः ओम अनंत सरसे श्री वेंकटेशाय नमः ओम अनंताक्षाय श्री वेंकटेशाय नमः ओम अनंत चरणाय श्री वेंकटेशाय नमः ओम श्रीशैल निलयाय श्री वेंकटेशाय नमः ओम दामोदराय श्री वेंकटेशाय नमः ओम नीलमेघनिभाय श्री वेंकटेशाय नमः ओम ब्रह्मदेवदेव विश्वरूपाय श्री वेंकटेशाय नमः ओम वैकुंठागत सद्यम विमानांतर्गताय श्री वेंकटेशाय नमः ओम अगस्त्य दर्चिदाने च यशोदगोचराय श्री वेंकटेशाय नमः ओम वासुदेवाय श्री वेंकटेशाय नमः ओम हरये श्री वेंकटेशाय नमः ओम तीर्थपंचकवासने श्री वेंकटेशाय नमः ओम वासुदेव प्रियाय श्री वेंकटेशाय नमः ओम जनकेष्ट प्रदाय श्री वेंकटेशाय नमः ओम मार्कंडेय महातीर्थ जात पुण्य प्रदाय श्री वेंकटेशाय नमः ओम वाक्पति ब्रह्मदात्रे श्री वेंकटेशाय नमः ओम चंद्रलावण्यदादिने श्री वेंकटेशाय नमः ओम नारायण नगेशाय श्री वेंकटेशाय नमः ओम ब्रह्मदुक्लाप्सवाय श्री वेंकटेशाय नमः ओम शंखचक्ररसत्करतलाय श्री वेंकटेशाय नमः ओम ध्रुवन्मुखसुत विग्रहाय श्री वेंकटेशाय नमः ओम केशवाय श्री वेंकटेशाय नमः ओम नित्य यौवनमूर्तये श्री वेंकटेशाय नमः ओम अर्थितार्थ प्रदात्रे श्री वेंकटेशाय नमः ओम विश्वतीत्यागहारिणे श्री वेंकटेशाय नमः ओम तीर्थस्वामी सरस्नाथ मनुजाभीष्ट प्रदायने श्री वेंकटेशाय नमः ओम कुमाराधारिकावासस्कन्दाभीष्ट प्रदाय श्री वेंकटेशाय नमः ओम जानदक्क समद्भोत्तमोत्रणे श्री वेंकटेशाय नमः ओम कूर्ममूर्तये श्री वेंकटेशाय नमः ओम किन्नरध्वंसदापान्त प्रदात्रे श्री वेंकटेशाय नमः ओम विभवे श्री वेंकटेशाय नमः ओम वैखानस मुनिश्रेष्ठ पूजिताय श्री वेंकटेशाय नमः ओम सिंहासन निवासाय श्री वेंकटेशाय नमः ओम श्रीमन्नारायणाय श्री वेंकटेशाय नमः ओम सद्भक्त नीलकंठाक्षर सिंहाय श्री वेंकटेशाय नमः ओम कुमुदाक्ष गणश्रेष्ठ सैनावत्य प्रदाय श्री वेंकटेशाय नमः ओम दुर्मेध प्राणहत्रे श्री वेंकटेशाय नमः ओम श्रीधराय श्री वेंकटेशाय नमः ओम क्षत्रियांतकरामाय श्री वेंकटेशाय नमः ओम मत्स्यरूपाय श्री वेंकटेशाय नमः ओम पांडवाय प्रहत्रे श्री वेंकटेशाय नमः ओम श्रीकराय श्री वेंकटेशाय नमः ओम उपत्यका प्रदेश शंकर त्यागमूर्तये श्री वेंकटेशाय नमः ओम रुक्मार्ज लक्ष्मी कृत तपस्विने श्री वेंकटेशाय नमः ओम सल्लक्ष्मीकराम्भोज दत्तकल्हार सृजय श्री वेंकटेशाय नमः ओम सारग्राम निवासाय श्री वेंकटेशाय नमः ओम शुक्रद्गोतराज श्री वेंकटेशाय नमः ओम नारायणार्चेशकृषाय श्री वेंकटेशाय नमः ओम मृगयासिकाय श्री वेंकटेशाय नमः ओम वृषभासहारणे श्री वेंकटेशाय नमः ओम अंजना गोत्रपते श्री वेंकटेशाय नमः ओम वृषभाचलवासने श्री वेंकटेशाय नमः ओम अंजना सुधात्रे श्री वेंकटेशाय नमः ओम माधवी यागहारिणे श्री वेंकटेशाय नमः ओम प्रियंग प्रियभक्षाय श्री वेंकटेशाय नमः ओम श्वेतगोलवराज श्री वेंकटेशाय नमः ओम नीलदेन पयोदार सेकते होद्भवाय श्री वेंकटेशाय नमः ओम शंकर प्रियमित्राय श्री वेंकटेशाय नमः ओम चोलपत्र प्रियाय श्री वेंकटेशाय नमः ओम सुधर्मिणी सुचैतन्य प्रदात्रे श्री वेंकटेशाय नमः ओम मधुगातने श्री वेंकटेशाय नमः ओम कृष्णार्क्य विप्रवेतांत देशगत्व प्रदाय श्री वेंकटेशाय नमः ओम वराहाचलनाथाय श्री वेंकटेशाय नमः ओम बलभद्राय श्री वेंकटेशाय नमः ओम त्रिविक्रमाय श्री वेंकटेशाय नमः ओम महते श्री वेंकटेशाय नमः ओम ऋषिकेशाय श्री वेंकटेशाय नमः ओम अच्युताय श्री वेंकटेशाय नमः ओम नीलाद्रिलजाय श्री वेंकटेशाय नमः ओम क्षीराब्जनादाय श्री वेंकटेशाय नमः ओम वैकुंठाचलवासने श्री वेंकटेशाय नमः ओम मुकुंदाय श्री वेंकटेशाय नमः ओम अनंताय श्री वेंकटेशाय नमः ओम विरिंचाभ्यर्थितानेत सौम्यरूपाय श्री वेंकटेशाय नमः ओम सुवर्णमकरीस्नाथ मनुजाभीष्ट प्रदायने श्री वेंकटेशाय नमः ओम वराहाद्बलभद्राय श्री वेंकटेशाय नमः ओम गोविंदाय श्री वेंकटेशाय नमः ओम श्रीनिवासाय श्री वेंकटेशाय नमः। ओम श्रीं श्रियै नमः, ओम धृत्यै नमः, ओम पवित्रे नमः, ओम प्रमोदान्यै नमः, ओम हरिण्यै नमः, ओम पूष्ण्यै नमः, ओम क्षोण्यै नमः, ओम मह्यै नमः, ओम श्रीं श्रियै नमः, ओम श्रीं लोकदात्रे नमः, ओम श्रीं ब्रह्ममात्रे नमः ओं श्रीं पद्मनेत्रायै नमः ओं श्रीं पद्ममुख्यै नमः ओं श्रीं प्रसन्नमुखपद्मायै नमः ओं पद्मकान्तिन्यै नमः ओं श्रीं बिल्वमनस्ताजिन्यै नमः ओं श्रीं विष्णुपत्यै नमः ओं श्रीं विचित्रदक्षमधारिण्यै नमः ओं श्रीं पृथुश्रोण्यै नमः ओं श्रीं पक्वबिल्वपलापीततुङ्गस्तङ्गिन्यै नमः ओं श्रीं सुरत्न पद्मपद्रपादतलायै नमः ओं शुभायै नमः ओं नवरत्नकेयूरकाञ्चिरा नूपरिशोभितायै नमः ओं श्रीं यक्षकन्दम संलिप्त सर्वाङ्गायै नमः ओं श्रीं कटकोज्ज्वलायै नमः ओं श्रीं माङ्गल्याभरणैश्चिक्ते मुक्ताहारैर्विभूषितायै नमः ओं श्रीं ताटङ्कैर्वंशैशोभानमुखध्वजायै नमः ओं श्रीं पद्महस्तायै नमः ओं श्रीं हरिवल्लभायै नमः ओं श्रीं ऋग्वजस्सामरूपायै नमः ओं श्रीं विद्यायै नमः ओं श्रीं अब्धिजायै नमः ओं श्रीं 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 श्रियै नमः। ओं शरणं पवित्रं विदधं पुराणं येन भूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूताः अपिबात्मानो वाजन्तां तद्विष्णोः परमं पदं सदा पश्यन्ति सूर्यः विवेव चक्षुरादतं तद्विप्रासो विपण्यवो जागृवागं सस्यमिन्धते विष्णार्यत्परमं पदम्। श्रीवैकुण्ठविरक्ताय स्वामि पुष्करिणी तटे रमयाय रममाणाय वेङ्कटेशाय मङ्गलम्। గోవిందా. यजमानस्य मनोवाञ्छाफलसिद्ध्यर्थं क्रियमाण श्रीनिवास दिव्यानुग्रह विशेषो मा कर्मणि सभ्याग्नौ उत्तहोमं तदञ्च पारमात्मज होमं होष्ये। ओम अरितेन मन्यस्व मतेन मन्यस्व मतेन मन्यस्व देवसविता प्रसुवा। अतो देवा बन्धु नो यतो विष्णुर्विचक्रमे सप्तदाम विस्वाहा इदं विष्णुर्विचक्रमे त्रेधान्यते पदं समूढमस्य वागुं सुरे स्वाहा त्रीणि विचक्रमे विष्णुर्गोपादाभ्यः धर्माणि धारयन् स्वाहा कर्माणि पश्यते यतो व्रतानि पश्यसे इन्द्रस्य युज्यः सखा स्वाहा परमं पदकं सदा पश्यन्ति सूर्यः दिवेव चक्षुराददग् स्वाहा तद्विप्रासोऽपि पन्यवो जागृवागं सस्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा विष्णोर्नकं वीर्याणि प्रवोचं यः पार्थिवानि विममे रजागुं श्रियास्कभायुत्तरकं सदस्थं विचक्रमाणस्तेजोरुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णो स्नप्रेस्तो विष्णो स्योरसि विष्णो द्रवमसि वैष्णवमसि विष्णवे त्वा स्वाहा। तस्य प्रियमपि पादो अस्यान्नरो यत्र देवयवो मदन्ति विक्रमस्य दहिबन्धरिक्ता विष्णोः पदे परमे मद्भवत्स स्वाहा। పూర్ణాహుతి హంతహోమం అవుతూ ఉన్నది. అందరూ కూడా చక్కగా పూర్ణాహుతిని దర్శనం చేసుకోండి. ఆసనం ప్రజలపయ విష్ణువే నమః. పాద్యవద్యవాద్యవలు సమర్పయామి విష్ణువే నమః. సర్వోపచార పూజాన్ని సమర్పయామి. ధూపమాచరామయామి. దీపం దర్శయామి. అర్ఘ్యమాచమనం సమర్పయామి విష్ణువే నమః. సర్వోపచార పూజాన్ని సమర్పయామి. विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा। इदं विष्णुर्विचक्रमे त्रेधानुदधे पदम् समूढमस्य पाकं सुरे स्वाहा। श्रीनिवासा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा। कर्माणि पश्यते यतो व्रतानि पश्यसे इन्द्रस्य युज्यः सखा स्वाहा। परमं परजुं जरा पश्यन्ति सूरयः दिवेव चक्षुराददग्गु स्वाहा। पन्यभोजा ध्रुवां सस्यमिन्दते विष्णोर्यत्परमं पदग्गु स्वाहा। विद्वाननष्टभृतेन पूर्णमाहुतं जहोमि मनसा प्रजापतये स्वाहा। ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఆపరముక్కులవాడ అనాథరక్షక గోవింద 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 ప్రధాన విద్వాననష్టధృతేన పూర్ణమాహుతం జహామి మనసా ప్రజాపతయే స్వాహా. అగ్నిర్భక్తకు స్వాహా. వేదిర్భక్తకు स्वाहा। पृथिवी भक्तगु स्वाहा। गन्धर्वास्त्रस्यैव भक्तगु स्वाहा। अग्निजीर्णगु स्वाहा। द्यौर्जीर्णगु स्वाहा। औषधि वनस्पति गन्धर्वाप्सरसश्चैव जीर्णगु स्वाहा। समन्तां बर्हिरभिषाकृतेन समादित्ये सर्वस्तं मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्गां दिव्यन्नभो गच्छतु यत्स्वाहा। ॐ इन्द्राय दुहामि स्वाहा। अग्निस्तृप्यतो अग्निस्तृप्यतो वेदिस्तृप्यतो द्यौस्तृप्यतो पृथिवी तृप्यतो ब्रह्माद्याः तृप्यन्ताम् ओषधरसगन्धर्वाप्सरसश्चैव तृप्यन्ताम्। सर्वमसि सर्वं मे भूया स्वाहा। अक्षितमक्षिते दुहोमि। अक्षितमक्षिमक्षे क्षेष्ठा। राज्यां मार्जयन्तां दक्षिणायां दिशमासा पितरो मार्जयन्तां प्रतीच्यां दिशि गुहा पशवो मार्जयन्तामधीच्यां दिश्याप वनस्पतयो वनस्पतयो मार्जयन्तां ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम्। सोदरादरेर्नायेभ्यो मार्जयन्तां नाहं प्रजां पराशितं यानस्य या परेष्टना। त्रिभुवनयानः सम्पादो पितः। तं तं तन्वन् रजसो भानुमन्विः ज्योतिष्मतः पथो रक्षधिया कृतान्। कल्पनं वै तदोजुवामपोपरुर्पवदै व्यञ्जनं स्वामियोनिमपि गच्छता अच्छत्र प्रजया भूया सम्मापरासेति मत्पया आपोयिष्ठामयो भवस्सह भूते तदातना। आप्यायन्तामापो ओषधयो मरुतां पृषदयश्च दिवं गच्छतु उतो नो वृष्टिमेरय स्वाहा। सुध्यन्तां देवसदनगं सुध्यन्तां शुभसदनम्। भूतिष्माते लभते नित्यं सर्वयज्ञकृतं भवेत्। अग्निमारुतयो भूतिः। आदित्यस्य मो नमः। त्रियाजुषं जमदग्ने कश्यपस्य त्रियाजुषम्। देवानां त्रयायुषं तन्मे अस्तु त्रियायुषं दीर्घायत्वाय बलाय शताय शतं च वक्षसे त्रियायुषम्। अपोष्टामय भवस्तान भूर्तेर्धातना। महेरणाय चक्षुषे। ऊर्ज मे स्वरश्च मे यज्ञोपजते नमश्च। यत्तेऽन्योनं तस्मै तौपयक्ते तीर्थं तस्मै ते नमः। बालकृतं वा चरितं वा पुष्पहीनं वा होत्रहीनं वा वषडत्ताहारमुपाग्नये जातवेदसे भगवान् प्रज्वलित ॐ नमः। ॐ यत्ते अग्ने तेजस्तेनाहं तेजस्वे भूयासमित्ते अग्ने वर्चस्तेनाहं वर्चस्वे भूयासं यत्ते अग्ने रस्तेनाहमरस्वे भूयासं मयि मेधां मयि प्रजां मयि यज्ञस्तेजोर्दातु मयि मेधां मयि प्रजां मयि इन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां भ्याजोर्दातु उद्भयं तमसाः। ज्योत्य सूर्यं दृशे यवरुजान्महतोर्नवात् विप्राजमानस्सरस्य मध्यात् समावृषभो प्रायश्चित्तनैशानि ओपधर्मात्मजानि वै कृष्ण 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 कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मवा स्वभावात् करोमि यज्ञस्य सदनं परस्मै नारायणाय समर्पयामि। सर्वं श्रीनिवासार्पणमस्तु। ब्रह्मणे नमः, सोमाय नमः, पुनः पाच्यार्चाचमनान् समर्पयामि। ब्रह्मसोमाभ्या नमः, सर्वोपचारपूजान् समर्पयामि। अग्निपुरुषाय नमः, पुनः पाच्यार्चाचमनान् समर्पयामि। अग्निपुरुषाय नमः, आज्योपहारं निवेदयामि, गुरोपहारं निवेदयामि। यत्र यत्र दुरश्रेष्ठावत् संवारचार च यत्र ब्रह्मादयो देव तत्र यच्च उतासन आवायतेभ्य सर्वाभिदेवताभ्यो नमः। स्वे स्वे स्थानमुपगच्छन्तु। भूरजायमानैदक्षैः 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 भूर्भुवस्वरजायमानय सक्षैः।